अथ देव्याः कवचं विनियोगः। ॐ अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अङ्गन्या स्वप्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तसती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच ॐ यदुगुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतं विप्रा सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकम् पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति च अष्टमम् नवमं सिद्धदात्री च नवदुर्गा प्रकीर्तिता। उक्तानि तानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः। न तेषां जायते किञ्चित् शुभं रणसङ्कटे न पदं तस्य पश्यामि शोकदुःखभयं नहि। यस्तु भक्त्या स्मृतानूनं तेषां बुद्धे प्रजायते ये त्वां स्मरन्ति देवेशे रक्षसे तान् संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपाधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरणभूषिता। इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानावर्णशोभाढ्या नानारत्नशोभिताः। दृश्यन्ते अर्थमारूढ़ा देव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिमहलं च मुशलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानां अभयाय च धारयन्त्यायुधानित्यं देवानां च हिताय वे। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी। त्राहि मां देवी दुर्पक्षे शत्रूणां भयवर्धिनी। प्राच्यां रक्षतु मामिन्द्रियाग्नेयामग्निदेवता दक्षिणे वतु वाराही नैऋत्यां खड्गधारिणी। प्रतीच्यां वारुणी रक्षेद वायव्यां मृगवाहिनी। उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी। ऊर्ध्वं ब्रह्माणि मे रक्षेद तस्ताद् वैष्णवी तथा। एवं तसिद्धो रक्षच्चामुण्डा शववाहना जया मे चाग्रतः पातु जया पातु पृष्ठतः। अजिता वाम पार्श्वे तु दक्षिणे च पराजिता शिखामद्योतिनी रक्षेदु मामूर्ध्नि व्यवस्थिता। मालाधरी ललाटे च भ्रुवो रक्षेद यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये घण्टा च नासिके। शङ्खिनी चक्षुषोर्मध्ये श्रुत्योर्द्वारवासिनी। कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी। नासिकायां सुगन्धा च उत्तरष्ठे च चर्चिका। अधरे चामृतकला जिह्वायां च सरस्वती। दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका। घण्टिकां चित्रघण्टा च महामाया च तालुके। कामाक्षे च तुकं रक्षेद वाचं मे सर्वमङ्गला। ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवावहे कण्ठे नलिकां नलकूबरी। स्कन्धयोः खड्गिनी रक्षेद बाहू मे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषु च। रक्षाञ्छुलेश्वरी रक्षेत् वृक्षौ रक्षेत् कुलेश्वरी। स्तनौ रक्षेन् महादेवी मनः शोकविनाशिनी। हृदये ललिता देवी उदरे शूलधारिणी। नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा। नूतना काम्यढ्यं हृदये महिषवाहिनी। कट्यां भगवती रक्षेत् जानूनि विन्ध्यवासिनी। जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी। गुल्फयोन्नारसिंही च पादपृष्ठे कुतेजसी। पादाङ्गुलीषु श्री रक्षेत् पादातस्थलवासिनी। नखान् दृष्टा कराले च केशांश्चैवोर्धकेशिनी। रोमकूपेषु कौबेरी तुचं वागीश्वरी तथा। रक्तमज्जावसामासां स्थिमीनां च पार्वती। अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी।
पद्मावती पद्मकोशे कफे चूड़ामणिस्तथा ज्वालामुखी नखज्वालामभिद्या सर्वसंदशो शुक्रं ब्रह्माणि मे रक्षेच्छायां क्षत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्षन् मे धर्मधारिणे प्राणापानोत्थाव्यानामुदानं च समानकम् वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च सप्तस्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षन् नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्या च चक्रिणीं गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षचण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मी विजया सर्वतः स्थिता रक्षाहीनं चितस्थानं वरितं कवचेन तु तत्सर्वं रक्ष्मी देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदिच्छेत् शुभमात्मनः कवचेनावृतो नित्यं यत्रैव गच्छते तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामे स्वपराजितः रेड्यकेतु भवेत् कवचेनावृतः पुमान् इदं तु दिव्याः कवचं देवानां दुर्लभम् यः पठेत् प्रेतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेत् वर्षस्थं सागरमपमृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थायं चैव कृत्रिमं चापि यदृशम् अविचाराणि सर्वाणि यन्त्रेन्द्राणि भूतले भूचराः खेचराश्चैव रजस्योपदेशिका सहजा कुलजा माला डाकिनी शाकिनी तथा अंतरिक्षाचरा घोरा डाकिन्यस्य महाबला ग्रहभूत पिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षस्य वेतालाः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे संस्थिते मानुन्नतिर्भुद्राग्नस्तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सत्सतीं चण्डीं कृत्वा तु कवचं पुरा यावद् भूमण्डलं धत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रके देहान्ते परमं स्थानं सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मुदते ॐ तत्सत् श्रीजगदम्बार्पणमस्तु श्रीदेव्याः कवचं सम्पूर्णम् अथर्वलास्तोत्रम् ॐ नमश्चण्डिकायै विनियोगः ॐ श्रीजगदलास्तोत्रमन्त्रस्य विष्णो ऋषिः अनुष्टुप्छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बाप्रीतये सप्तसती पाठाङ्गत्वेन जपे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमोऽस्तुते जय त्वं देवी चामुण्डे जय भूता विहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तुते मधुकैटवविद्रावी विधातृवरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो देहि महिषासुरनिर्नाशे भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि द्विषो देहि रक्तबीजावधे देवी चण्डमुण्डा विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो देहि शुम्भस्यैवानुशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि द्विषो देहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो देहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो देहि अतभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो देहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो देहि चण्डिके सततं ये त्वामर्चन्ति भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो देहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो देहि विधेहि द्विषतां नाशं विधेहि बलमुच्चकैः
रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि देवि कल्याणं विधेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरोरत्नानिधृष्टचरणम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं सस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचंड दैत्यदर्पघ्नि चंडिके प्रणदाय मे रूपं देहि जयं देहि यशो देहि द्विषो जहे चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहे कृष्णेन संस्तुते देवी सुस्वप्नस्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहे हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहे इंद्राणी प्रतिशतभाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचण्डदौर्दण्डादित्यदर्पविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी भक्तजनोद्दाम दत्तानन्दोदयम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नी मनोरमां देहि मनोदत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं खण्डरः स तु सप्तशती संख्यावरमाप्नोति सम्पदाम् ॐ तत्सश्रीजगदम्बार्पणमस्तु श्रीदेव्यार्गलास्तोत्रं सम्पूर्णम् अथ कीलकम् विनियोगः ॐ श्रीकीलकमन्त्रस्य श्रीशिवऋषिः अनुष्टुप्छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः ॐ नमः चण्डिकायै मार्कण्डेय उवाच ॐ शुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सौमार्धधारिणे सर्वमेतद्विजानीयान्मन्त्राणामविकीलकम् सोऽभिक्षेममाप्नोति सततं याप्य तत्परः सिद्धमुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिध्यते न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जातेन सिद्धेत सर्वमुच्चाटनादिकम् समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारशः समाप्तर्न च पण्डस्य तामिथावन्यन्यनाम् स्वभिक्षेममाप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्यामिष्टाम्यां वा समाहितः ददाति प्रगृह्णाति नानथै सा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायेनां नित्यं जप्ति संस्फुटम् सिद्धः स गणेशोऽपि गन्धर्वो जायते नरः न चैवाप्यर्थस्तस्याभयं क्वापि ह जायते नापमृत्युवशं याति मृत्यो मोक्षमुवाप्नुयात् ज्ञात्वा प्रारम्भपूर्वीतो न कुर्वाणो नश्यते तो ज्ञातेव सम्पन्नं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यन्ते ललनाजले तत्सर्वं तत्प्रसादेन तेन जाप्यामिदं शुभम् सनस्तु जाप्यमानस्मिन् स्तोत्रे सम्पत्तिरुच्यकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः हरो मोक्षः स्तुवते शानकिञ्जनैः ॐ तत्सत् श्रीजगदम्बार्पणमस्तु श्रीदेव्याः कीलकस्तोत्रं सम्पूर्णम्।